श्रीगुरुभ्यो नमः। हरिः ओम्। समाश्रयेत् गुरुं भक्त्या महाविश्वासपूर्वकं निक्षिपेत् सर्वभारांश्च गुरोः श्रीपादपङ्कजे। तर्कं तन्त्रञ्च विदुषा विदुषां तोषकारिका क्रियते जगदीशेन शब्दशक्तिप्रकाशिका। पूर्वेद्युः निपातलक्षणम् अस्माभिः चिन्तितं। तस्य समन्वयः अपि चिन्तितः। यः शब्दः केवले यादृशस्वार्थे शब्दान्तरार्थस्य तादात्म्येन अन्वयबोधं प्रत्यसमर्थः सुबादिप्रत्ययेभ्यः प्रत्येकं भिन्नः सः तादृशार्थे निपातः इति लक्षणं, तथा च तस्य समुच्चयादिषु च इत्यादि निपातेषु समन्वयः अपि तत्र दृष्टः वर्तते। इदानीं वाक्यलक्षणं चिन्तयामः। 260 ननु यदि प्रकृतिः प्रत्ययः निपातो वा स्वार्थोपस्थितिद्वारा अन्वयबोधं कुर्यात् प्रत्येकमात्रं निराकाङ्क्षशब्दसहकृतं वा किं न कुर्यात्। मिलितानामेव तेषां तथात्वं तु सर्वत्र असम्भवी इत्यतः आह इति 12तमकारिकायाः अवतरणमत्र क्रियते। प्रकृतिः तथा च निपातो वा, प्रकृतेः लक्षणम् अभिहितमेव पूर्वं। प्रकृतिः या वर्तते, निपातो वा यः वर्तते, सः प्रत्येकमपि निराकाङ्क्षं सत् अथवा निराकाङ्क्षशब्दसहकारेण विनैव अर्थबोधं जनयतु इति। यथा इदानीं काचन प्रकृतिः स्वीकृता घटः इति। घटः, पटः, मठः इत्यादि तत्र प्रकृतयः यत्र प्रयुक्ताः तादृशादपि किं भवतु, वाक्यार्थबोधः भवतु, शाब्दबोधः भवतु इति। मिलितानामेव तेषां तथात्वं तु सर्वत्र असम्भवी। इदानीं सामान्यतः अस्माभिः शाब्दबोधः कुत्र उपपाद्यते? घटम् आनय इत्यत्र एतादृशवाक्यात् शाब्दबोधः अस्माभिः उपपाद्यते। अथवा नैयायिकमते तत्र घटम् इत्यत्रापि शाब्दबोधः उपपाद्यते, घटनिष्ठं कर्मत्वम् इति। घटपदेन घटपदार्थः उपस्थापितः, अम्प्रत्ययेन च कर्मत्वम् उपस्थापितं, तयोश्च सम्बन्धः निष्ठत्वं सम्बन्धः। अतः घटनिष्ठं कर्मत्वम् इत्यपि इदानीम् इति शाब्दबोधः आनुभाविकः वर्तते। परन्तु अत्र प्रत्येकमपि इदानीं बोधं जनयतु इत्यतः तत्र उक्तं वाक्यभावम् अवाप्तस्य सार्थकस्यावबोधतः सम्पद्यन्ते शाब्दबोधः न तन्मात्रस्य बोधतः। सार्थकस्य प्रकृत्यादेः वाक्यताम् आपन्नस्यैव स्वार्थोपस्थितिद्वारा अन्वयबोधकत्वम्। अन्वयबोधकत्वम्, अन्वयबोधः शाब्दबोधः, तादृशशाब्दबोधजनकत्वं कस्य इत्युक्तौ प्रत्ययादेः वाक्यताम् आपन्नस्यैव शाब्दबोधजनकत्वं। प्रकृत्यादेः वाक्यताम् आपन्नस्यैव शाब्दबोधजनकत्वं। सा च प्रकृतिः कीदृशी? सार्थिका या प्रकृतिः, अर्थवती या प्रकृतिः, तादृशप्रकृत्यादेः वाक्यताम् आपन्नस्यैव अन्वयबोधजनकत्वं। सा प्रकृतिः साक्षात् शाब्दबोधं न जनयति। प्रकृतिः पदं साक्षात् शाब्दबोधं न जनयति, तत्र द्वारं भवति उपस्थितिः। अतः स्वार्थोपस्थितिद्वारा इति उक्तम्। अतः स्वार्थोपस्थितिद्वारा अन्वयबोधजनकत्वं सार्थकप्रकृत्यादेः वर्तते, तदपि वाक्यतामापन्नस्यैव वर्तते। वाक्यताम् अनापन्नस्य
प्रत्येकं तत् शब्दबोधजनकं न भवति। अतः विशेषणविशेष्यभावेन एकवाक्यताप्राप्तस्यैव सार्थकस्य प्रकृतिप्रत्ययादेः ज्ञानात् शब्दबोधः भवति। अतः केवलं घट इत्युक्ते वा अथवा अम् इति प्रयुक्ते वा तत्र शब्दबोधजनकत्वं तस्य प्रकृतेः वा प्रत्ययस्य वा नास्ति। किन्तु यदा तद् मिलितं भवति साकाङ्क्षञ्च भवति, अव्यवहितोत्तरत्वसम्बन्धेन अंपदे घटपदवत्ता च यदा निश्चितो भवति तदैव शब्दबोधं जनयति। अतः विशेषणविशेष्यभावेन एकवाक्यताप्राप्तस्यैव सार्थकस्य प्रकृतिप्रत्यययोः ज्ञानात् किं भवति? शब्दबोधः भवति। न तु प्रत्येकस्य निराकाङ्क्षसहितस्य वा। प्रत्येकस्यापि शब्दबोधजनकत्वं नास्ति, मिलितानामपि आकाङ्क्षा यदि नास्ति, यथा प्रसिद्धमुच्यते घटः कर्मत्वम् आनयनं कृतिः इत्यादिरीत्या यदि तत्र तत्तद्वाचकपदमेव यदि प्रयुज्यते तादृशस्थलेपि किं न भवति? वाक्यार्थबोधः न भवति। किन्तु एतादृशविशिष्टनिश्चयः अपेक्षते। कीदृशविशिष्टनिश्चयः? अव्यवहितोत्तरत्वसम्बन्धेन अंपदे घटपदवत्ता निश्चयः अपेक्षते। एवञ्च वाक्यभावम् आप्तस्य कारिकायाः अर्थः कथ्यते। वाक्यभावम् आप्तस्य सार्थकस्य वाक्यभावम् आप्तस्य तथा वाक्यभावमाप्तस्य सार्थकस्य अवबोधतः ज्ञानात्। अवबोधतः नाम ज्ञानात्। कस्य ज्ञानात्? सार्थकस्य प्रकृतिप्रत्ययादेः ज्ञानात्। तदपि कीदृशस्य? वाक्यभावमाप्तस्य। सम्पद्यन्ते शब्दबोधः न तन्मात्रस्य बोधतः। वाक्यभावमाप्तस्य सार्थकस्य शाब्दबोधः सम्पद्यन्ते न तन्मात्रस्य बोधतः इति। तदुत्तरम् अग्रिमकारिकायाः अवतरणिका। इदानीं क्रमेण लक्षणान्येव कथ्यन्ते। वाक्यलक्षणमुच्यते, वाक्यघटकीभूत तादृशप्रकृतेः लक्षणं यद्यपि अभिहितं पूर्वं, तथापि इदानीं नाम कतिविधं तथा च तस्य लक्षणम् इत्यादिकम् उक्त्वा तदुत्तरं क्रमेण विचारः आरभ्यते। अतः इदानीं वाक्यं यदि समूहः तदा मिथः निराकाङ्क्षस्यापि तस्य अन्वयबोधकत्वापत्तिः। अतः वाक्यं लक्षयति। वाक्यं यदि शब्दसमूहः इदानीं वाक्यस्य किं लक्षणं सम्पन्नं? तर्हि शब्दसमूहत्वं वाक्यत्वम् इति पर्यवसितं। तर्हि शब्दसमूहत्वं वाक्यत्वम् इति यदि लक्षणं क्रियते भवद्भिः, तर्हि शब्दसमूहः परस्परं निराकाङ्क्षशब्दानामपि तत्र समूहः यत्र वर्तते तादृशसमूहादपि शब्दबोधः स्यात्। तदर्थमुच्यते वाक्यं यदि शब्दसमूहः इत्येव यदि वाक्यं तदा मिथः निराकाङ्क्षस्यापि तस्य अन्वयबोधकत्वापत्तिः। अतः वाक्यं लक्षयति मिथः साकाङ्क्षशब्दस्य व्यूहो वाक्यं चतुर्विधं सुप्तिगन्तचयोनैवम् अतिव्याप्त्यादिदोषतः। यादृशशब्दानां यादृश विषयिताक अन्वयबोधं प्रति अनुकूला परस्पर आकाङ्क्षा तादृश शब्दस्तोमः एव तथाविधार्थे वाक्यम्। तत्र परस्पर आकाङ्क्षा विशिष्टशब्दसमुदायः वाक्यम् इति लक्षणं पर्यवस्यति। वाक्यस्य लक्षणं कथं पर्यवस्यति? परस्पर आकाङ्क्षा विशिष्टशब्दसमुदायत्वं वाक्यत्वं। परस्पर आकाङ्क्षा विशिष्टशब्दसमुदायत्वं वाक्यत्वम् इति लक्षणम्। शब्दसमुदायः यः अस्ति स च ते शब्दाः परस्पर आकाङ्क्षाविशिष्टाः भवेयुः। तादृशपरस्पर आकाङ्क्षाविशिष्टाः ये शब्दाः तादृशशब्दानां यः समुदायः सः समुदायः एव वाक्यम् इति गद्यते।
मितस्साकाङ्क्षशब्दस्य व्यूहः व्यूहः नाम समुदायः वाक्यम् इति एतावता लक्षणमभिहितं तदुत्तरं चतुर्विधम् इति तस्य चातुर्विध्यं तस्य विभागः अत्र इदानीं कथ्यते सुप्तिगन्तचयोनैवम् अतिव्याप्त्यादिदोषतः इति एकत्र समन्वयं पश्यामः यादृशशब्दानां यादृशार्थविषयिताक अन्वयबोधं प्रति अनुकूला परस्पराकाङ्क्षा तादृशशब्दस्तोमः एव इति घटम् इत्यत्र यादृशशब्दानां घट अम्प्रत्ययादीनां यादृशार्थविषयिताक अन्वयबोधं प्रति यादृशार्थनिष्ठविषयतानिरूपिता या विषयिता तादृशविषयिताश्रयः भवति अन्वयबोधः अतः यादृशार्थः इत्युक्तौ कर्मत्वं घटनिष्ठम् इत्यर्थः तादृशार्थविषयक बोधं प्रति अनुकूला कारणीभूता परस्पर आकाङ्क्षा तादृशशब्दस्तोमः परस्पर आकाङ्क्षावत् तादृशशब्दस्तोमः घट इति प्रातिपदिकमर्थात् प्रकृतिः तथा च अम् प्रत्ययः एतादृशस्तोम एव तथाविधार्थे वाक्यम् तादृशवाक्यं चतुर्विधमिति अग्रे तस्य विभागः कथ्यते केवलम् इदानीं प्रतिज्ञामात्रं कृतमस्ति तस्य चातुर्विध्यमस्ति इति तत् चतुर्विधं किम् इति तु अग्रे वक्ष्यते तत्र वह्निना सेकः इत्याद्यपि वाक्यमेव वह्निना सेकः इत्याद्यपि वाक्यमेव प्रथमदिने एव अस्माभिः अयं विषयः चिन्तितः वह्निना सिञ्चति इति वाक्यस्थले योग्यता नास्ति इति विषयः चिन्तितः सेचनं निरूपकत्वसम्बन्धेन वह्निनिष्ठकरणत्ववत् इति बुद्धिं प्रति सेचनं निरूपकत्वसम्बन्धेन वह्निनिष्ठकरणत्वाभाववत् इति निश्चयः प्रतिबन्धकः भवति बाधनिश्चयः अर्थस्य बाधः अत्र वर्तते अथवा सेचनं वह्निकरणकम् इति बुद्धिं प्रति सेचनं वह्निकरणकत्ववत् इति बुद्धिं प्रति वह्निकरणकत्वाभाववत् इति निश्चयः प्रतिबन्धकः भवति अतः वह्निना सेकः इत्याद्यपि वाक्यमेव परन्तु बाधितार्थकत्वात् अयोग्यं बाधितार्थकत्वादिदं वाक्यम् अयोग्यं नाम इदं वाक्यं प्रमाणं न भवति प्रमितिजनकत्वं यस्मात् नास्ति तस्मात् अस्य प्रामाण्यं नास्ति इदानीं पूर्वेद्योः अस्माभिः चिन्तितं शशविषाणम् इति वाक्यमपि अस्माकं लक्ष्यमेव अस्ति तत्रापि समन्वयः इष्टः एव जगदीशमते अतः शशविषाणं तथा च ह्रदः वह्निमान् कूर्मरोम इत्यादिस्थले तत्र समन्वयः इष्टः एव इति कृत्वा तस्य शाब्दबोधजनकत्वं तु अङ्गीक्रियते परन्तु सः अयोग्यः भवति नाम प्रामाण्यचिन्ता यदा क्रियते तथा प्रमाणभूतशब्दानामेव विचारः भवति न तु अप्रमाजनकशब्दानां विचारः अतः तादृशसन्दर्भे तस्य प्रामाण्यं यस्मात् नास्ति तादृशवाक्यानां यस्मात् प्रामाण्यं नास्ति तस्मात् तस्य विचारः सम्प्रति न क्रियते शाब्दमतेः आहार्यत्वोपगमे निर्वह्निः वह्निमान् पचन् न पचति इत्यादिकमपि वाक्यमेव इदानीं वस्तुगत्या शाब्दबोधः कदाचिदपि आहार्यात्मकः न भवति पूर्वं मया उपपादितं परोक्षं सर्वं निश्चयात्मकमेव इति यस्मात् नियमः वर्तते अतः संशयात्मकोऽपि न भवति तथा च आहार्यात्मकोऽपि न भवति किं नाम आहार्यम् आहार्यज्ञानं नाम किम् बाधकालीन इच्छाजन्यज्ञानम् अयि भो आहार्यं नाम किं बाधकालीन इच्छाजन्यज्ञानं नाम पर्वतः वह्निमान् इति ज्ञानं वर्तते यद्यपि पर्वतः वह्निमान् इति ज्ञानं यद्यपि वर्तते तादृशज्ञानसत्त्वेपि इच्छा जायते आत्मनि पर्वते वन्यभावज्ञानं मे जायताम्
पर्वते वन्यभावज्ञानं मे जायताम् इति तत्र इच्छा जायते। इच्छा या अस्ति सा सर्वतो प्रबला, सर्वसामग्र्यपेक्षया इच्छासामग्री इच्छाघटितसामग्री प्रबला भवति। अतः यस्मात् तत्र पर्वते वन्यभावज्ञानं मे जायताम् इति इच्छा वर्तते तस्मात् निर्वह्निः इति ज्ञानं तत्र भवितुमर्हति। अतः निर्वह्निः वह्निमान्, निर्वह्निः वह्निमान् इति आहार्यज्ञानं तत्र सम्भवति। वस्तुगत्या शाब्दबोधः आहार्यः न भवति, शाब्दबोधः आहार्यात्मकः यद्यपि न भवति। तस्मादेव ग्रन्थकारेण आहार्यत्वोपगमे इति उक्तं। यदि स्वीक्रियेत शाब्दबोधः आहार्यात्मकः अपि यदि स्वीक्रियेत तदा निर्वह्निर्वह्निमान् इति वाक्यादपि शाब्दबोधः इष्टः एव, अस्यापि वाक्यत्वम् इष्टमेव। निर्वह्निः वह्निमान् पचन् न पचति इत्यादिकमपि वाक्यमेव। नो चेत् अपार्थकमेव। यदि शाब्दबोधः आहार्यात्मकः यदि नाङ्गीक्रियेत तर्हि इदम् अपार्थकमेव। यादृशबोधत्वावच्छेदेन आहार्यत्वं तादृशबुद्ध्यर्थं प्रयुक्तपदानामेव तथाविधार्थबोधं प्रति अपार्थकत्वात्। अपार्थकम् इति उक्तं। कथं तस्य अपार्थकत्वं, कुतः अपार्थकत्वम् इति उच्यते। यादृशबोधत्वावच्छेदेन आहार्यत्वं तादृशबुद्ध्यर्थं प्रयुक्तपदानामेव तथाविध अर्थबोधं प्रति अपार्थकत्वं। यादृशबोधत्वावच्छेदेन आहार्यं नाम किं? वन्यभाववान् वन्यभाववत् अभिन्नः पर्वतः वह्निमदभिन्नः इति बोधः। निर्वह्निः इत्यस्य कः अर्थः? वन्यभाववान् इत्यर्थः। अतः वन्यभाववदभिन्नः पर्वतः वह्निमदभिन्नः इति तत्र शाब्दबोधः जायते। पर्वतः इति मया भवतां बोधार्थम् उक्तम्। अस्मिन् वाक्ये तु पर्वतपदं नास्ति, परन्तु तादृश विवक्षितः कः पदार्थः इति बोधनार्थं केवलं मया पर्वतशब्दप्रयोगः कृतः। एवञ्च वन्यभाववदभिन्नः वह्निमदभिन्नः इत्येव तत्र निर्वह्निः वह्निमान् इत्यनेन शाब्दबोधः जायते। तत्र आहार्यत्वं तादृशबुद्ध्यर्थं प्रयुक्तपदानाम्, एतादृशशाब्दबोधजननार्थं प्रयुक्तपदं किं? प्रयुक्तपदानि कानि? निर्वह्नि वह्निमान् इति। तथाविधार्थबोधं प्रति वन्यभाववदभिन्नः वह्निमदभिन्नः इति बोधं प्रति किं भवति? अपार्थकं भवति। इदानीं वार्तिकस्य कारिकायाः उत्तरार्धस्य व्याख्यानं क्रियते। सुप्तिगन्तचयोनैवम् अतिव्याप्त्यादिदोषतः इति कारिकायाम् उक्तं। तस्य व्याख्यानं ग्रन्थकृता क्रियते। यत्तु सुप्तिगन्तचयः वाक्यम् इति अमरसिंहैः उक्तं तन्न युक्तं। सुप्तिगन्तचयः वाक्यम् इति उक्तं। सुप्तिगन्तचयः नाम सुबन्ततिगन्तपदसमुदायः एव वाक्यम् इति अमरकोशकारः यः अमरसिंहः वर्तते तेन उक्तमस्ति। तर्हि तन्मतरीत्या इदानीं किं जातं? वाक्यं नाम सुबन्ततिगन्तसमुदायः। तर्हि तस्य उदाहरणं किं भवेत् तन्मतरीत्या? चैत्रः ग्रामं गच्छति, चैत्रः पठति इति। इदानीं सुबन्ततिगन्तसमुदायः वाक्यम् इति भवद्भिः उच्यते चेत् इदं यद् लक्षणमस्ति तद् लक्षणम् अतिव्याप्तिग्रस्तं भवति। अस्य लक्षणस्य अतिव्याप्तिः भवति। कुत्र अतिव्याप्तिः भवति? घटः, पटः, मठः इति इदानीं पदत्रयं प्रयुक्तं क्रमेण। अत्र सुबन्तचयः अस्ति वा न वा? सुबन्तसमुदायः अस्ति वा न वा? तर्हि सुबन्तसमुदायः अत्र अस्ति इति कृत्वा अस्यापि वाक्यत्वापत्तिः, तेन शाब्दबोधः अपि स्यात्। तथा च तिङन्तं, तिङन्तचयः कुत्र अस्ति? पचति, क्रीडति, पठति इत्यादि स्थले किं वर्तते? तिङन्तसमुदायः अस्ति। तत्रापि इदानीं किं स्यात्? अतिव्याप्तिः स्यात् इति इदानीं शङ्कते। तन्न युक्तं। एवम् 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 एवम्
हा तदेव तया उक्तं हा नाम चयः उभयत्रापि तस्य अन्वयः सुबन्तसमुदायः तिङन्तसमुदायः इति तदा तु कापि बाधा न भविष्यति न तथापि बाधः अस्ति एव किल इदानीं तत्र सुबन्तचयः सुबन्तसमुदायः कुत्र अस्ति घटः पटः मठः इत्यत्र सुबन्तसमुदायः वर्तते तस्यापि वाक्यत्वापत्ति अग्रे तिगन्तस्ति भवति अत्रापि योगविभागः भवति चेत् भवति अत्रापि तु वाक्यं भवितुं शक्नोति कथं तत्र सुप्तिगन्तचयो वाक्यम् एवमस्ति एतस्य योगविभागः वयं कुर्मः सुप्चयः वाक्यम् एवं तिङ् चयः वाक्यम् एवं तर्हि सुप् अस्ति अत्र घटः पटः मठः तिङ् अस्ति भवति पचति तर्हि अत्र अतिव्याप्तिदोषः इदानीम् आगमिष्यति वा आम् अवश्यं तर्हि अत्र इदानीं पठति पचति इति क्रीडति इति इदानीं यत्र समुदायः स्वीक्रियते तत्र इदानीं वाक्यत्वं नेष्टं तादृशात् कश्चन बोधः जायते वा अखण्डः विशेषणविशेष्यभावापन्नः बोधः जायते वा विशिष्टबोधस्तु न भवति अतः तादृशबोधजनकत्वाभावात् तत्र तादृशसमुदायस्य अलक्ष्यत्वं तदेव तस्य विवरणं क्रियते अग्रे ग्रन्थकृता एव सुबन्तादेः प्रत्येकसमुदायविकल्पेन अतिव्याप्तेः प्रसङ्गात् न हि घटं पटम् इत्याकारः पचति गच्छति इत्यानुपूर्विको वा शब्दसमुदायः वाक्यं न वा घटः पचति इत्येतयोः प्रत्येकं न वाक्यं नाम घटं पटं मठम् इति यद्वर्तते एतादृशसुबन्तसमुदायः यः अस्ति तस्यापि वाक्यत्वं नास्ति परन्तु भवता यद् लक्षणं कृतं सुबन्तचयः सुबन्तसमुदायत्वं वाक्यत्वं तिङन्तसमुदायत्वं वाक्यत्वम् इति तर्हि घटः पटः मठः इत्यत्रापि किं वर्तते सुबन्तसमुदायत्वमस्ति इति कृत्वा तत्र अतिव्याप्तिः भवति एवमेव तिङन्तसमुदायः कुत्र वर्तते पचति पठति क्रीडति इत्यत्र तिङन्तसमुदायः अस्ति तादृशसमुदायत्वस्य तत्र सत्वात् किं भवति वाक्यत्वापत्तिः अव्याप्त्यापत्तेश्च घटम् इति प्रयुक्तं केवलं घटम् इति प्रयुक्तं तत्र समुदायः अस्ति वा समुदायः तु नास्ति तत्र केवलं तत्र घटपदम् अम्प्रत्ययश्च वर्तते सुबन्तघटपदं वर्तते तत्र तु समुदायः नास्ति इति कृत्वा तादृशवाक्यलक्षणस्य तत्र अव्याप्तिश्च नैयायिकमतरीत्या तु सुप्तिगन्तं पदं नास्ति शक्तं पदं घटपदस्य घटे शक्तिः अम्प्रत्ययस्य च कर्मत्वे शक्तिः यस्माद् वर्तते तर्हि शक्तपदद्वयमत्र अस्ति शक्तं पदद्वयमस्ति अतः शक्तपदद्वयोः सत्वात् तदर्थयोः अन्वयेन तदर्थयोः घटकर्मत्वयोः अन्वयेन कश्चन बोधः जायते घटनिष्ठं कर्मत्वमिति अतः घटम् इति प्रयुक्तेपि तत्र शाब्दबोधः इष्टः तादृशशाब्दबोधजनकत्वञ्च घटम् इत्यस्य यस्माद् वर्तते तस्मात् तस्य वाक्यत्वम् इष्टं परन्तु तत्र सुबन्तसमुदायः नास्ति सुबन्तम् एकमेव पदमस्ति अतः सुबन्तम् एकमेव पदमस्ति इति कृत्वा तत्र वाक्यलक्षणस्य अव्याप्तिरपि भवति अमरसिंहकृतवाक्यलक्षणस्य तत्र अव्याप्तिरपि भवति एवम् अस्ति नाम अन्यतरदस्ति चेदपि अलम् उभयमपि सर्वत्र अपेक्षयति नाभिप्रायः सुबन्तसमुदायो वा तिङन्तसमुदायः तथा वक्तुं शक्यते किल क्लेशः भवति क्वापि तथा न भवति चैत्रः गच्छति पश्य इत्यादि स्थले समन्वयः भवेत् केवलं तदा तिङन्तसमुदायः गच्छति पश्य इत्यादि स्थलेषु चैत्रः गच्छति तं पश्य इत्यादिकं तदा वाक्यद्वयमेव भवति पश्य मृगो धावति इत्यादि स्थले धावन्तं मृगं पश्य इति
अतः कया विवक्षया तैः लक्षणं कृतम् इति चिन्तनीयमेव। तत्र प्रायः केवलं समुदायः इति मास्तु, आकाङ्क्षादिकं योजनीयमिति लक्षणे इति तेषाम् अभिप्रायः। एवं तथापि तादृशस्थले समुदायः नैव भवति। एकं यत्र इदानीं चैत्रः ग्रामं गच्छति इत्यत्र वाक्यत्वम् इष्टं, तेषामपि इष्टमेव। तत्र तु समुदायस्तु लभ्यते एव, पदानां समुदायस्तु शब्दानां समुदायः भवति एव, आकाङ्क्षादिविशिष्टश्च वर्तते, तस्मात् समन्वयः। तिङन्तसमुदायः नास्ति किल? अनन्तसमुदायः भवेदिति नास्ति, तत्तु विशिष्य लक्षणे प्रवेशनीयमिति नास्ति, एतैः तथैव उक्तम्। न एतैः अमरसिंहमते तावत् अमरसिंहः अमरसिंहमते अस्मन्मते क्लेशः नास्ति। परिष्करणीयः। तदेव तत्तु परिष्करणीयमेव। किमुच्यते? हाँ सत्यं, परन्तु सा द्वितीयपक्षः अस्ति। क्रिया वा कारकान्विता इति लक्षणान्तरं कृतं। सर्वत्र न भवति, अव्यापिस्तु भवति तस्यापि। अत्र तदेव आकाङ्क्षादिकं यदि न योज्यते तर्हि अवश्यं दोषः अस्ति। न तत्तु अस्माभिः खण्डनीयमेव अस्ति। अतः वयं तु अलङ्कृत्य शिरच्छेदः मास्तु, साक्षात् शिरच्छेदमेव कुर्मः। इति न वा घटः पचति इत्येतयोः प्रत्येकं न वाक्यं। घटः इति वा पचति इति वा तस्य किं न स्यात्, वाक्यत्वं न स्यात्। क्रियारहित अत्र किञ्चित् शोधनमस्ति। क्रियारहितं न वाक्यम् अस्ति इत्यादिकस्तु प्राचां क्रियावाक्यं क्रियारहितं न वाक्यमम्। अत्र किञ्चित् शोधनमस्ति, पङ्क्तिशोधनमस्ति। अस्ति इत्यादि एवमस्ति। क्रियारहितं न वाक्यम् अस्ति इत्यादिकस्तु प्राचां प्रवादः। क्रियारहितं न वाक्यमस्ति इत्यादिकं तु प्राचां प्रवादः। निरीक्ष्यते। क्रियारहितं एकतिं घटितं वाक्यमिति उच्यते। तदेव। अतः अयं प्राचां प्रवादः अश्रद्धेयः इति उक्तं। नाम क्रियासहितं वाक्यं क्रियासहितात् यथा वाक्यत्वं, क्रियासहितस्य यथा वाक्यत्वं, तथैव क्रियारहितस्यापि वाक्यत्वम् इष्टमेव। इदानीमेव अस्माभिः चिन्तितं घटम् इत्यत्र क्रियाभावेपि तस्य वाक्यत्वम् इष्टमेव। अतः क्रियारहितमपि वाक्यं इष्टमेव इति कृत्वा अयं प्रवादः यः प्राचीनानां सः अश्रद्धेयः। अत्र महोदय क्रियारहितं वाक्यम् अस्ति वा क्रियारहितं न वाक्यं? तदेव क्रियारहितं न वाक्यम् इति यः तेषां प्रवादः सः अश्रद्धेयः। अस्तु, रहितं न वाक्यं। क्रियारहितं न वाक्यम् इति। वाक्यमित्युक्ते एकतिं घटितम् इति। एकतिं तिङन्तं किञ्चित् भवेदेव पदमिति यत् अस्ति भवत्योः सर्वत्र अध्याहारः इति तैः उच्यते। भूतले घटः इति उक्तं चेत् बोधः न भवति। भूतले घटः अस्ति इति तत्र अध्याहारः कर्तव्यः इति। अस्ति भवत्योः सर्वत्र अध्याहारः इति खलु मतं भवताम्। अतः तेन विना शब्दबोधः न भवति इति यः प्रवादः अस्ति सः अश्रद्धेयः। कुतः? तद्रहितादपि वाक्यात् शब्दबोधः अस्माकं तु नैयायिकानां तु भवति। अस्ति भवतीनाम् अध्याहारं विनैव अस्माकं साक्षादेव तत्र बोधः जायते। प्रकृतिं विभजते। निरुक्ता प्रकृतिर्द्वेधा नाम धातुप्रभेदतः यत् प्रातिपदिकं प्रोक्तं तन्नाम्नो नातिरिच्यते। निरुक्ता प्रकृतिः द्वेधा। प्रकृतिः या वर्तते सा द्विविधा। नाम धातुप्रभेदतः। नाम रूपप्रकृतिः, धातुरूपप्रकृतिः इति
नामधातुप्रभेदतः प्रकृतिः द्विविधा यत् प्रातिपदिकं प्रोक्तं तत् नाम नातिरिष्यते यत् प्रातिपदिकम् इति वैयाकरणानां परिभाषा वर्तते तत् नाम्ना नातिरिच्यते तदेव नाम इत्यपि नाम इति अस्माभिः व्यवह्रियते अत्र निरुक्ता प्रकृतिः इति कारिकायाम् उक्तं ग्रन्थकारेण कारिकायां निरुक्ता प्रकृतिः इति उक्तं तत्र छन्दोभङ्गः भवति तस्मात् किञ्चित् पदं योजनीयमिति अस्माकं यथा शब्ददारिद्र्यं तथा तेषां तु शब्ददारिद्र्यं नास्ति ते तु महान्तः अतः तत्र अनावश्यकतया तत्र निरुक्ता इति पदं न प्रयुक्तं तत्र सार्थक्यं तत्र प्रदर्शयति स्वयं ग्रन्थकृदेव ग्रन्थकार एव निरुक्ता न तु साङ्ख्यानामेव जगदुपादानभूता निरुक्ता प्रकृतिः नाम पूर्वं यस्याः प्रकृतेः लक्षणमुक्तम् अस्माभिः सा प्रकृतिः एव प्रकृते इदानीं विवक्षिता वर्तते विभागार्थं विवक्षिता प्रकृतिः का इत्युक्तौ पूर्वं यदस्माभिः लक्षितं न तु साङ्ख्यानां या प्रकृतिः साङ्ख्यमते या प्रकृतिः इत्यनेन सर्वेषाम् उपादानभूता प्रकृतिः इति किञ्चित् स्वीक्रियते तैः पुरुषस्तु पुष्करपलाशवन्निर्लेपः प्रकृतिः कर्त्री इति उक्तम् अतः प्रकृतिः एव तत्र कर्त्री भवति इति सर्वेषाम् उपादानभूता या प्रकृतिः इति उच्यते जडभूता सा प्रकृतिः अत्र न विवक्षिता किन्तु प्रकृतिशब्देन यत्र प्रत्ययस्य उत्पत्तिः भवति यस्मात् प्रत्ययस्य उत्पत्तिः भवति तादृशप्रकृतिः एव अत्र विवक्षिता पूर्वमपि अस्य लक्षणं कृतमस्ति प्रत्ययार्थेन सह अन्वितः सन्नेव यः स्वार्थं बोधयति सा प्रकृतिः इति तत्र पूर्वम् उपस्थापितं वर्तते निरुक्ता न तु साङ्ख्यानामेव जगदुपादानभूता यच्च पाणिनिप्रभृतिभिः प्रातिपदिकं प्रकृतिः इत्युक्तं तदपि नाम्नः नातिरिच्यते पाणिनिप्रभृतिभिः प्रातिपदिकम् इति यदुक्तं तदेव प्रकृतिशब्देन अस्माभिः अत्र विवक्षितमस्ति तथा अतः नाम्ना नातिरिच्यते प्रकृतेः यः विभागः अस्ति नाम धातुरिति तत्र नाम्नः तत् नातिरिच्यते न अतः विभागस्य न्यूनता विभागन्यूनता नास्ति विभागन्यूनता नास्ति इत्युक्तौ नाम प्रातिपदिकमिति अपरः कश्चन प्रभेदः अस्ति तादृशनामधातुभ्यां भिन्नं किञ्चित् वर्तते इति भ्रमः कदाचित् शिष्याणां भवेत् तदर्थमेव विभागन्यूनता नास्ति तस्यैव अयं प्रभेदः इति अस्मादुक्तं तत्र प्रथमोद्दिष्टं नाम लक्षयति प्रथमतः नाम्नः तत्र लक्षणमुच्यते येन स्वीय यदर्थस्य मुख्यतः प्रतिपादने सोत्तरप्रथमापेक्ष्य तन्नाम स्यात् तदर्थकम् यादृशशब्देन सोपस्थाप्य यदर्थमुख्यविशेष्यक अन्वयबोधार्थं सोत्तरप्रथमाविभक्तिः अपेक्षते तादृशः शब्दः तदर्थकं नाम इति उक्तं तस्य आदौ संक्षेपतः अर्थं पश्यामः स्वकीयार्थस्य विशेष्यतया अन्वयबोधने सोत्तरप्रथमादिविभक्तिसापेक्षं तत्तदर्थकं नाम इति तत्र लिखितम् इदानीं स्वकीयस्य अर्थस्य विशेष्यतया अन्वयबोधने सोत्तरप्रथमादिविभक्तिः अपेक्षते चैत्रः इति यदा प्रयुज्यते चैत्रः इत्यत्र चैत्रशब्दः प्रकृतिः भवति चैत्र इति प्रकृतिर्भवति तस्य तत्र इदानीं प्रथमाविभक्त्यर्थ एकत्वस्य अन्वयः भवति प्रथमायाः एकत्वमर्थः तादृश एकत्वस्य अन्वयः कुत्र भवति चैत्रे भवति पूर्वेद्युः मया कश्चन नियमः उक्तः प्रकृतिः प्रत्ययो सहार्थं ब्रूतः प्रत्ययार्थः प्रधानम् इति प्रत्ययार्थः प्रधानमिति उक्तं प्रत्ययार्थः मुख्यविशेष्यविधया भासते इति अत्र तु एकत्वं चैत्रे प्रकारविधया भासते तर्हि नियमभङ्गः भवेत् खलु इति चेत् प्रत्ययार्थः प्रधानं नाम प्रत्ययस्य तत्र अर्थद्वयं पूर्वेद्युः उपपादितं खण्डशक्तिः इत्यादिकं तर्हि अर्थद्वयं संख्या अपि बुध्यते कारकमपि बुध्यते
तर्हि कारकमेव तत्र मुख्यविशेष्यविधया भासते, संख्यादिकं तु तत्र मुख्यविशेष्यविधया न भासते। संख्या तत्र अप्रधाना एव भवति, कारकमेव तत्र प्रधानं भवति। प्रत्ययार्थः प्रधानमित्यस्य कः अर्थः? प्रत्ययार्थभूतकारकं तत्र प्रधानं भवति। तिङर्थस्थलेपि प्रत्ययार्थः प्रधानमित्युक्तौ कृतिः एव तत्र प्रधाना भवति, न तु कालः वा संख्या वा। एवञ्च प्रकृते सोपस्थाप्य प्रथमा विभक्तिः अपेक्षते मुख्यविशेष्यक अन्वयबोधार्थम्। इदानीं समन्वयं प्रदर्शयामि। घटः इति यदा प्रयुज्यते तदा यादृशशब्देन सोपस्थाप्य यदर्थमुख्यविशेष्यक अन्वयबोधः। स्वं घटपदं सोपस्थाप्यः अर्थः घटपदार्थः, तन्मुख्यविशेष्यकः अन्वयबोधः घटः एकत्ववान् इति अन्वयबोधः। अस्मन्मते तु घटः इति शब्दादपि शब्दबोधः भवति, घटः एकत्ववान् इति शब्दबोधः। तादृशशब्दबोधार्थं स्वोत्तरप्रथमा विभक्तिः अपेक्षते। तादृशः शब्दः यादृशशब्देन इति घटपदं पूर्वं स्वीकृतमासीत्, तादृशशब्दः इति तत्र इदानीं नाम्नि लक्षणसमन्वयः क्रियते। इदमेव च नाम्नः लक्षणम्। शब्दः एव तदर्थकं नाम। घटादयो हि शब्दाः प्रथमान्तत्वेन निश्चिताः एव स्वार्थमुख्यविशेष्यकं बोधम् उत्पादयन्ति, न तु अन्यथा। स्वार्थघटमुख्यविशेष्यकबोधम् उत्पादयति, न तु अन्यथा। न हि घटः इत्यादितः इव घटात् इत्यादितः अपि घटादिमुख्यकः सुबर्थसंख्यादेः अवगमः। इदानीं घटः इत्यत्र घटः तत्र मुख्यविशेष्यविधया भासते, एकत्वं प्रकारविधया भासते। घटः एकत्ववान् इति शब्दबोधः जायते। परन्तु घटात् इति पञ्चमी, द्वितीया वा तृतीया वा स्वीकर्तुं शक्यते, परन्तु ग्रन्थकृता तत्र पञ्चम्यन्तप्रयोगः कृतः। घटात् इति यत्र प्रयुक्तं तादृशस्थले घटपदमस्ति, तथा च तदुत्तरं पञ्चमीप्रत्ययः वर्तते। तर्हि पञ्चमीप्रत्ययस्य तत्र अपादानत्वमर्थः, पञ्चम्याः तत्र अपादानत्वमर्थः। तथा च तादृशपञ्चमीप्रत्ययेन एकत्वमपि बुध्यते। घटादित्यत्र अपादानत्वमपि पञ्चमीप्रत्ययेन बुध्यते, तथा च एकत्वमपि बुध्यते। तर्हि अर्थद्वयमस्ति। अत्र घटः मुख्यविशेष्यविधया न भासते, घटः मुख्यविशेष्यविधया न भासते। एकत्वं यदस्ति तदेकत्वं कुत्र अन्वेति? घटे अन्वेति। परन्तु घटः कुत्र? अपादानत्वे अन्वेति। घटात् जलं पतति, घटात् जलं पतति इत्यत्र अपादानत्वमर्थः, नाम घटापादानकजलस्य पतनं तत्र बुध्यते। तर्हि तत्र घटस्य कुत्र अन्वयः भवति? अपादानत्वे अन्वयः भवति। पञ्चम्यर्थ अपादानत्वे अन्वयः। तर्हि अपादानत्वमुख्यविशेष्यकः अयं बोधः, न तु घटमुख्यविशेष्यकः अयं बोधः। तर्हि एकत्वस्य कुत्र अन्वयः इत्युक्तौ घटपारतन्त्रेण प्रत्ययार्थे कुत्र अन्वयः भवति? नाम अपादानत्वे अन्वयः भवति। तस्यैव मुख्यविशेष्यत्वमस्ति। एकत्वं घटे अन्वेति, घटः अपादानत्वे प्रत्ययार्थे अन्वेति। अतः किं भवति? एकत्वविशिष्टः घटः, घटविशिष्ट अपादानत्वम्, एकत्वविशिष्ट घटविशिष्ट अपादानत्वम्। एवञ्च घटात् इत्यादितः अपि घटादिमुख्यकः सुभर्तसंख्यादेः अवगमः न हि। एवं पीतपटः इत्यादिकः समासोऽपि स्वोत्तरं प्रथमाप्रतिसन्धानदशायामेव पटादिमुख्यधर्मिकस्य पीताद्यन्वयबोधस्य जनकः। पीतपटः इति तत्र समासः कृतः अस्ति। पीतश्चासौ पटश्च पीतपटः इति तत्र कर्मधारयसमासः वर्तते। कर्मधारयसमासश्च अभेदबोधकः। समासोऽपि स्वोत्तरं प्रथमाप्रतिसन्धानदशायामेव पटादिमुख्यधर्मिकस्य पीताद्यन्वयबोधस्य जनकः भवति।
एवञ्च किं भवति तत्र यदा पटपदोत्तरं पीतपटः इत्यत्र पटपदोत्तरं यदा प्रथमा प्रतिसन्धानं भवति, प्रथमा यदा निश्चिता भवति, प्रथमार्थेन सह तस्य अन्वयः नाम प्रथमार्थ एकत्वस्य तत्र मुख्यविशेष्यत्वं यदा पटस्य तदेव किं भवति पीतत्वस्य तत्र अन्वयः भवति। तर्हि घटे पीतत्वमपि भासते एकत्वमपि भासते। तर्हि पीतत्वविशिष्टः पटः एकत्ववान्, पीतत्वविशिष्टः पटः एकत्ववान् इति शाब्दबोधः तत्र भवति। अत एव नापदं प्रयुञ्जीत इति तत्र वृद्धाः। नाम यदा तादृश प्रथमाप्रतिसन्धानं नास्ति, अत एव इत्युक्तौ प्रतिसन्धानं नियमेन अपेक्षते। प्रथमाप्रतिसन्धानाभावे न अपदं प्रयुञ्जीत, नापदं प्रयुञ्जीत इति वृद्धैः उक्तं। पदस्यैव प्रयोगः कर्तव्यः, अपदस्य प्रयोगः न कर्तव्यः। यस्य सुबन्तत्वं वा तिङन्तत्वं वा नास्ति तस्य पदत्वमेव नास्ति, तत् अपदं भवति, असाधुपदम्। अपदम् इत्यस्य कः अर्थः? असाधुपदम् इत्यर्थः। एकः शब्दः सुष्ठुप्रयुक्तः सम्यक् ज्ञातः स्वर्गे लोके कामदुग्भवति इति तत्र वाक्यमस्ति। अतः वयं धन्याः स्मः यत् अस्माकं या भाषा वर्तते तामेव भाषां तेपि तैरपि उपयुज्यते, इन्द्रादिभिः अपि, स्वर्गलोके इन्द्रादिभिरपि उपयुज्यते। ये अत्र संस्कृतं सम्यक् जानन्ति तत्र गत्वा लैङ्ग्वेज् प्राब्लं न भवति। इन्द्रेण सह किञ्चित् इन्द्रस्य निकटे गत्वा किञ्चित् प्रष्टव्यमस्ति एतादृशम् अपेक्षते इति, वृथा तत्र श्रमः अनुभोक्तव्यः भवति। अतः अत्रैव सम्यक् संस्कृतं यदि वयं जानीमः तत्र गत्वा सुलभतया तैः सह वार्तालापः कर्तुं शक्यते, अपेक्षितं सर्वं स्वीकर्तुमपि शक्यते। अतः भवतां यद्यदपेक्षते तद्वाचकपदम् अत्रैव सम्यक् ज्ञात्वा गच्छन्तु। तत्र पुनः अमरकोशादिकं निष्कास्य द्रष्टुम् अवसरः न भवेत्। अतः साधुशब्दस्यैव प्रयोगः कर्तव्यः, असाधुशब्दस्य प्रयोगः न कर्तव्यः। तर्हि असाधुशब्दः कदा भवेत्? यदा प्रथमान्ततया अनुसन्धानं सुबन्ततया तिङन्ततया वा अनुसन्धानं यदि न स्यात् तर्हि तस्य असाधुत्वमेव। घट इति केचन संस्कृते एव प्रयोगं कुर्वन्ति। तत्र घट अस्ति, आनय इति वदन्ति। इदं तु संस्कृते घट इति तु नास्ति, घटः इत्येव प्रयोक्तव्यम्। पदं विभक्त्यन्तम्, अत्र नापदं प्रयुञ्जीत इत्यत्र पदशब्देन किं विवक्षितं? विभक्त्यन्तं पदं विवक्षितम्। पीतपटरूपम् इत्यादौ अपि न अवान्तरवाक्यार्थबोधपूर्वकः महावाक्यार्थबोधः। पटादिनाम्नः प्रथमान्तत्वाभावेन तदर्थे पीताद्यन्वयधियः पूर्वम् असम्भवात्। विशिष्टवैशिष्ट्यावगाहितायाः प्रमाणान्तरेण पटधर्मिकपीतनिश्चयादपि तत्र सम्भवात्। इदानीं पूर्वम् एकम् उदाहरणं स्वीकृतं, पीतपटः इति उदाहरणं। तत्र तावत् पटस्य मुख्यविशेष्यत्वमस्ति, तादृशपीतत्वस्य पटे अन्वयः भवति। इदानीं यद्वाक्यं स्वीकृतमस्ति पीतपटरूपम् इति वाक्यं स्वीकृतं। पीतपटरूपम् इत्यत्र तावत् पटपदोत्तरं प्रथमा नास्ति, पटपदोत्तरं तु प्रथमा नास्ति, पटपदोत्तरं रूपपदं वर्तते। अतः पीतपटरूपम् इत्यत्र प्रथमा यस्मान्नास्ति तस्मात् प्रथमायाः अनुसन्धानाभावे पूर्वम् अस्माभिः कः नियमः कृतः? प्रथमानुसन्धानाभावे प्रथमार्थस्य अन्वयेन विना तत्र पीतत्वस्य अन्वयः न भवति, नाम प्रथमानुसन्धानं विना पीतत्वस्य तत्र अन्वयः न भवति इति। अतः एव अत्र पटादिनाम्नः प्रथमान्तत्वाभावेन तदर्थे पीताद्यन्वयधियः पूर्वम् असम्भवात्। नाम खण्डशः शाब्दबोधः आदौ उपपाद्य अनन्तरं महावाक्यार्थबोधः इति कैश्चित् स्वीक्रियते। अतः पीतपटरूपम् इत्यत्र पीतत्वविशिष्टपटः पटः इत्यादि खण्डशः बोधम् अङ्गीकृत्य तदुत्तरं कश्चन महावाक्यार्थबोधः
इति नापेक्षते विशिष्टवैशिष्ट्यावगाहितायाः प्रमाणान्तरेण पटधर्मिकपीतनिश्चयादपि तत्र सम्भवात्। अतः तत्र किं भवति साक्षादेव तत्र महावाक्यार्थबोधः जायते। साक्षादेव तत्र महावाक्यार्थबोधः अखण्डः तत्र इदानीं शाब्दबोधः भवति। न च अन्योन्यपरस्परादिनामसु अव्याप्तिः येभ्यः प्रथमानाभिधीयते इति वृद्धस्मरणात् इति वाच्यम्। इदानीं येभ्यः प्रथमानाभिधीयते इति वृद्धस्मरणं यस्माद् वर्तते अन्योन्यशब्दात् तथा च परस्पर इति शब्दात् प्रथमा तत्र न भवति। तर्हि तत्र प्रथमायाः अभावात् तत्र किं न भवेत्, तत्र अव्याप्तिः, अस्य लक्षणस्य अव्याप्तिः इति शङ्कायाम् उच्यते। मल्लाभ्याम् अन्योन्यं हन्यते इत्यादौ मल्लयोः परस्परकर्तृकहननकर्मत्वान्वयानुरोधेन तेषां प्रथमान्तत्वात्। तत्र मल्लाभ्याम् अन्योन्यं हन्यते, मल्लाभ्याम् अन्योन्यं हन्यते, मल्लाभ्यां परस्परं हन्यते। मल्लः इत्युक्तौ ज्ञायते एव भवद्भिः पैल्वान्। तत्र तादृश मल्लाभ्यां किं भवति, परस्परं हन्यते। तत्र परस्परकर्तृक हननकर्मत्वान्वयानुरोधेन तेषामपि प्रथमान्तत्वात्। परस्परकर्तृक अन्योन्यकर्तृक कर्तृकत्वं तत्र इदानीं कयोः वर्तते, परस्परं कर्तृकत्वमस्ति इति कृत्वा कर्तृत्वमस्ति इति कृत्वा तत्र प्रथमा तत्र इष्यते एव, प्रथमान्तत्वं तत्र अस्ति एव। मल्लद्वयकर्तृकं परस्परकर्मकं हननम् इत्याकारकः तत्र शाब्दबोधः भवति। अन्योन्यपदं तत्र अन्योन्यपदस्य प्रथमान्तत्वविरहेऽपि नक्षतिः तत्र आख्यातस्य भावविहितत्वेन कर्मत्व अबोधकत्वादित्यतः अन्यथा इति। अन्यथा सकर्मकस्य हन्तेः भावाख्यातसाकाङ्क्षत्वानुपपत्तेः अकर्मकस्यैव धातोः तथात्वात्। सकर्मकस्य हन्तेः भावाख्यातसाकाङ्क्षत्व अनुपपत्तेः, भावाख्यातसाकाङ्क्षत्व अनुपपत्त्या अकर्मकस्यैव धातोः तथात्वात्। अतः तत्र किमपेक्षते, कर्तृत्वं यस्माद् वर्तते तत्र तस्मात् प्रथमा भवत्येव। प्रथमा यस्मादस्ति तस्मात् अन्योन्यम् इति तत्र प्रयोगः साधु एव, तस्य च नामलक्षणस्य तत्र समन्वयः भवत्येव। तद् यद् नाम इदानीम् अस्माभिः लक्षितं तस्य इदानीं विभागः उच्यते। रूढञ्च लक्षकञ्चैव योगरूढञ्च यौगिकं तच्चतुर्धा परैरूढयौगिकं मन्यतेऽधिकम्। तस्य इदानीं नाम्नः चातुर्विध्यम् अत्र उच्यते। रूढं लक्षकं योगरूढं यौगिकम् इति चतुर्विधं। किं किं? रूढं यौगिकम् इति चतुर्विधं भवति। परैः रूढयौगिकं मन्यते अधिकम्, अन्यैः तत्र रूढयौगिकम् इत्यपि अधिकं स्वीक्रियते। तत् अनपेक्षितम् अयुक्तम् इत्यादि विचारः अग्रे उपपाद्यते। तत् नाम नाम तच्चतुर्धा इत्यत्र तत्शब्दः वर्तते कारिकायां। तत्शब्देन किं ग्राह्यं? नाम ग्राह्यं। च त्रयम् अवधारणम्। रूढञ्च लक्षकञ्चैव योगरूढञ्च यौगिकम् इति। तेन किञ्चित् नाम क्वचिदर्थे रूढमेव, यथा गोप्रभृतौ गवादि। गोप्रभृतौ गवादि इदानीं गोपदं तत्र गवि रूढं भवति। गोपदं गवि रूढमस्ति, तस्मात् रूढपदस्य इदानीं समन्वयः क्रियते। रूढं पदं किं? गोपदमेव। गमेर् डोर् दाभाभ्यां नुर् धेट् इच्छेत् इच्छ इति तत्र उणादिसूत्रं वर्तते।
तत्र तदर्थश्च तस्य अर्थः कः भवति? गमधातूत्तरं डोः इति भवति। तथा च दा धातुः यः वर्तते, धा धातूत्तरं च नुर् भवति, धेट् धातूत्तरं च नुरि कारागमश्च तत्र भवति इति तत्र उणादिसूत्रस्य अर्थः। उणादिसूत्राणां तावत् उणादिप्रत्ययस्य तावत् शक्तिः नास्ति, उणादिप्रत्ययानां शक्तिः न भवति। अतः यस्माद् उणादिप्रत्ययानां शक्तिः नास्ति तस्मादत्र यौगिकत्वं नास्ति अस्य। तत्र गौः इत्यत्र उणादिप्रत्ययेन तत्र गौः इति निष्पत्तिः यस्मात् भवति तस्मात् गमधातूत्तरं डोर् भवति इति तत्र डो प्रत्ययः वर्तते, उण् प्रत्ययः। तस्मात् किं भवति? तत्र तस्य च अर्थः यस्मान्नास्ति, अर्थाभावात् तस्य यौगिकत्वं न। किन्तु इदं पदं रूढमेव पदम्। किञ्चिल्लक्षकमेव द्वितीयं तत्र उदाह्रीयते लक्षकं पदं, यथा तीरादौ गङ्गापदस्य, गङ्गापदं तीरे लाक्षणिकम्। अस्यापि विषये अस्माभिः पूर्वं चिन्तितमस्ति, शक्यसम्बन्धः लक्षणा इत्यादिकम्। आद्यव्युत्पत्त्या पूर्ववत् तीरे शक्तिग्रहस्य अविशिष्टत्वेपि किम् अजानिक प्रयोगापत्या तदप्रामाण्यकल्पना शक्तेः पूर्वपूर्वप्रयोगनियतत्वात्। इदानीम् आद्यव्युत्पत्त्या पूर्ववत् तीरे शक्तिग्रहस्य अविशिष्टत्वेपि, इदानीं यदा प्रप्रथमतः गङ्गापदं शृणोति तदा तीरस्य बोधस्तु न भवति। यदा गङ्गापदं शृणोति, गङ्गापदोत्तरं तत्र गङ्गापदश्रवणोत्तरं गङ्गायां घोषः इति प्रयुक्तं, गङ्गापदश्रवणोत्तरं तत्र बाधप्रतिसन्धानं भवति। घोषः गङ्गानिरूपितवृत्तित्वाभाववान् इति तत्र बाधज्ञानं भवति। गङ्गायां घोषः यस्मात् न सम्भावितः तस्मात् घोषे किं न भवति? गङ्गानिरूपितवृत्तित्वं न भवति। अतः घोषः गङ्गानिरूपितवृत्तित्वाभाववान् इति यदा बाधज्ञानं भवति, बाधज्ञाने जाते घोषः गङ्गाप्रवाहनिरूपितवृत्तित्ववान् इति तत्र शाब्दबोधः न सम्भवति। अतः एतादृशबाधप्रतिसन्धानेन अन्वय अनुपपत्तिज्ञानेन, अन्वय अनुपपत्तिः कयोः अन्वयः? घोषस्य प्रवाहेण सह अथवा सप्तम्यर्थवृत्तित्वेन सह, तादृश सप्तम्यर्थवृत्तित्वेन सह अन्वयः इदानीम् अनुपपद्यमानः सन् किं भवति? लक्षणा तत्र स्वीक्रियते। अतः पूर्वं अज्ञातमपि तत्र लक्षणावशात् लक्षणया तत्र तीरस्य तत्र बोधः भवति। शक्तिः तत्र तीरे कुतः नास्ति इत्युक्तौ पूर्वपूर्वप्रयोगनियतत्वात्। पूर्वेद्युः शक्तिः कथं गृह्यते इति उक्तं। शक्तिः वा निरूढलक्षणा वा कथं गृह्यते? अभियुक्तानाम् अनादिपरम्परया तत्र प्रयोगः अपेक्षते। तीरे तु गङ्गापदस्य अभियुक्तानाम् अनादिपरम्परया अभियुक्तानां प्रयोगस्तु नास्ति। तस्मात् तत्र इदानीं शक्तिः तु नास्ति। शक्तेः तत्र अभावात् शक्त्या तत्र तीरस्य तत्र अवगमः नास्ति इति कृत्वा लक्षणया तत्र तीरस्य बोधः भवति। योगरूढस्थले तस्य उदाहरणमस्ति पङ्कज इति परं। यथा पङ्कजाते पद्मादौ पङ्कजादि, पङ्कजात पद्मादौ पङ्कजशब्दस्य प्रयोगः भवति। पङ्कजाते पद्मादौ पङ्कजशब्दस्य प्रयोगः भवति। तत्र योगरूढमिति उच्यते। एतद्विषये भवद्भिः ज्ञायते एव। पङ्कजात इति पङ्कजनिकर्तृत्वांशः योगः, पद्मत्वविशिष्ट इति पद्मत्वांशः यः वर्तते सः रूढः इति तादृशयोगरूढात् पङ्कजस्य तत्र उपस्थितिः जायते। अत्र योगरूढमिति यदस्ति अत्र एकेन एकः अर्थः उपस्थापितः, अन्येन अन्यः अर्थः उपस्थापितः। नाम अवयवशक्त्या, योगः नाम किम्? अवयवशक्तिः।
अवयवशक्त्या पङ्कजनिकर्तृत्वम् उपस्थापितं, रूढ्या च पद्मत्वविशिष्टस्य उपस्थितिः भवति। तर्हि पङ्कजनिकर्तृभिन्नः पद्मत्वविशिष्टः इति किं भवति? पदार्थोपस्थितिः भवति, शाब्दबोधः न अयं। शक्त्या एव, अतः एव किं कृतं, योगरूढिः इति तत्र स्वीक्रियते। नाम एकया शक्त्या एकः अर्थः उपस्थापितः, अन्यया शक्त्या च अन्यः अर्थः उपस्थापितः। उपस्थितयोः अर्थयोः यदि अन्वयः यदि भवति, अन्वयज्ञानं भवति चेत् सः शाब्दबोधः इति उच्यते। परन्तु प्रकृते अयं न शाब्दबोधः, किन्तु अयं पदार्थोपस्थितिरेव। कुतः इत्युक्तौ योगरूढि इति या वृत्तिः वर्तते, शक्तिः वर्तते, तादृशयोगरूढ्याख्यशक्त्या एव तत्र किं भवति, तादृश अर्थः उपस्थितः भवति, अखण्डः अर्थः। पङ्कजनिकर्तृभिन्नः पद्मत्वविशिष्टः, पङ्कजनिकर्तृभिन्नः पद्मत्वविशिष्टः इति तत्र बोधः भवति। किञ्चित् यौगिकं, तस्य उदाहरणमस्ति पाचकः इति। पाचक इति तत्र यौगिकं पदम् इति उच्यते। पच धातुः अस्ति, नाम कश्चन पाचकः नाम पाचकशब्दस्य अर्थं न जानाति। यः पाचकशब्दस्य अर्थं न जानाति किन्तु व्याकरणकोशादिज्ञानञ्च तस्य वर्तते, यस्य व्याकरणकोशादिज्ञानम् अस्ति सः पाचकपदं जानात्येव इति भवतां मुखे दृश्यते। परन्तु तादृशस्थलविशेषः अस्ति, पचधातोः ज्ञानं वर्तते। तथा सति अकप्रत्यययोगे सति, तादृशप्रत्यययोगे सति प्रत्ययस्य च तत्र कर्तृत्वमर्थः। तर्हि प्रत्ययस्य कर्तृत्वमर्थः इति जानाति, पचधातोः विकृत्यनुकूलव्यापारः इत्यर्थः इत्यपि जानाति। तथा सति तयोः संयोगेन, तादृशप्रकृतिप्रत्यययोः तत्र योगेन पाककर्ता इत्यर्थः तत्र अवगम्यते। पाचकः इत्यनेन पाककर्ता इत्यर्थः तत्र अवगम्यते। अतः योगात् तत्र किं भवति, उपस्थितिः भवति, पदार्थस्य तत्र बोधः भवति। रूढयौगिकमपि अधिकं नाम, रूढयौगिकमपि अधिकं नाम, यथा मण्डपमहारजतादि तद्धि कदाचित् अवयववृत्त्या योगार्थमेव, कदाचिच्च समुदायशक्त्या रूढ्यर्थमेव अभिधत्ते इत्यपरेषां मतम्। तत्र रूढयौगिकमिति तैः स्वीक्रियते, अन्यैः अतिरिक्तमिदमिति। मण्डप इति वर्तते, मण्डं पिबति इति मण्डपः, नाम मण्डप इति शब्देन मण्डपानकर्ता, मण्ड इति पेयविशेषः, तादृशमण्डं पिबति इति मण्डपः इति मण्डपशब्देन कदाचित् मण्डपानकर्ता इति बोधः भवति। कदाचिच्च रूढ्य, तत्र गृहम् इत्यर्थः बुध्यते। मण्डपशब्देन कदाचित् रूढ्य गृहम् इत्यर्थः बुध्यते। अतः किं भवति, अत्र रूढयौगिकम् इति एतैः स्वीकृतं। नाम रूढ्या अन्यः अर्थः बुध्यते, योगेन अन्यः अर्थः बुध्यते। नाम योगरूढस्य रूढयौगिकस्य च किं वैलक्षण्यम् इति चेत्, योगरूढस्थले योगेन रूढ्या उभाभ्याम् एकः एव अर्थः उपस्थाप्यते। अवयवशक्त्या समुदायशक्त्या उभाभ्यामपि एकः एव पदार्थः उपस्थाप्यते। नाम पङ्कजनिकर्तृत्वविशिष्टः पद्मत्वविशिष्टः एकः एव अस्ति, तत्र पदार्थे भेदः नास्ति। परन्तु अत्र रूढयौगिकस्थले तावत् रूढ्या अन्यैव अर्थः बुध्यते, योगेन अन्यैव अर्थः बुध्यते। युगपद् बुध्यते इति नार्थः, कदाचित् तमर्थम् उपस्थापयति, कदाचित् येनमर्थम् उपस्थापयति इत्याशयः। अतः मण्डप इति मण्डपानकर्ता इति योगेन बुध्यते, रूढ्या तावत् गृहमित्यर्थः बुध्यते इति। गृहस्य मण्डपानकर्तुश्च भेदः अस्ति, अतः तादृशमण्डपानकर्तृबोधः कदाचिच्च गृहबोधः इति तन्मतम्। इदानीं मण्डपपदं यद्वर्तते,
कदाचित् इदं योगरूढम् इति मतं कस्यचित् इदं योगरूढमेव भवति, रूढयौगिकस्य इदम् उदाहरणं न भवति इति। कथमित्युक्तौ मण्डपशब्दस्य कः अर्थः उक्तः अस्माभिः? मण्डपानकर्ता इति। तथा च रूढ्या कः अर्थः उक्तः? रूढिः इत्यर्थः उक्तः। तर्हि योगेन रूढ्या च अत्र एकः एव अर्थः उपस्थाप्यते, कः? तादृशगृहरक्षकः, यः मण्डपानकर्ता, गृहस्य च यः रक्षकः, सः मण्डप इति शब्देन बुध्यते इति एकार्थबोधकत्वमेव अस्ति। अतः इदं योगरूढेरेव इदम् उदाहरणं, न तु रूढयौगिकस्य इदम् उदाहरणम् इति कदाचित् ब्रूयात्। तदर्थं द्वितीयम् उदाहरणं तत्र उक्तं, महारजत इति उदाहरणं। महारजत इति उदाहरणं, महच्च तत् रजतञ्च इति तत्र योगेन तत्र महारजतशब्देन रजतस्य बोधः भवति। नाम महत्त्वविशिष्टरजतं, महत्त्वविशिष्टरजतम् इत्यर्थबोधः भवति। महत् रजतमस्ति इति। रूढ्या तावत् महारजतम् इति शब्देन सुवर्णस्य बोधः भवति। अत्र इदानीं रजतस्य सुवर्णस्य च इदानीं किमस्ति? भेदः अस्ति। अतः योगेन अन्यः अर्थः बोधितः, रूढ्या अन्यः अर्थः बोधितः इति कृत्वा महारजतम् इत्यत्र महत्त्वविशिष्टरजतस्य बोधः योगेन, सुवर्णस्य बोधः रूढ्या इति भवति। इदानीं रजतस्य मौल्यं बहु वर्धितमस्ति, अतः महत्त्वं रजतेपि आगतं, सुवर्णतुल्यत्वं तत्रापि आगतमस्ति। अतः कदाचित् इदं योगरूढेः उदाहरणम् इत्यपि वक्तुं शक्येत। कदाचिच्च इति मतं। गौर्वाहिकः इत्यादौ तु शक्यार्थसदृशत्वावच्छिन्न बोधकतया गौणं गवादिपदं गोसदृशादौ लक्षकमेव न तु ततः भिद्यते। इदानीं भवता अयं विभागः कृतः, रूढं लक्षकं योगरूढं योगिकञ्च इति तत्र चातुर्विध्यमुक्तं। रूढयौगिकमिति अन्यैः उच्यते, मतान्तरमपि तत्र उक्तं, तद् न खण्डितं। तत्र अस्वारस्यं किञ्चित् प्रदर्श्य तत्र मतान्तरम् एवमस्ति इति बोधितं। परन्तु गौणी तु भवता नैव गणिता अत्र इति चेत् गौण्याः लक्षणायामेव अन्तर्भावः। तस्मात् गौणी न अतिरिक्ता स्वीक्रियते। गौः इत्यत्र गोसदृशः इति तत्र अर्थः बुध्यते। अथवा प्रसिद्धम् उदाहरणमस्ति सिंहो माणवकः इत्यादि स्थले। माणवके यदा शौर्यं तथा गाम्भीर्यं दृश्यते, तादृशसिंहवृत्तिगाम्भीर्यसदृशगाम्भीर्यस्य, सिंहवृत्तिशौर्यसदृशशौर्यस्य माणवके सत्वात् सिंहो माणवकः इत्यादि गौणीप्रयोगः यः भवति, सः लक्षणायामेव अन्तर्भवति। लक्षणा नाम स्वशक्यसम्बन्धः। सम्बन्धो लक्षणा इति कृत्वा माणवकस्य शक्तिः कुत्र? माणवके वर्तते। तत्सम्बन्धः इदानीं कुत्र वर्तते? सिंहे वर्तते। स्ववृत्तिधर्मसजातीयधर्मवत्वं सम्बन्धः। स्ववृत्तिशौर्यरूपधर्मसजातीयधर्मः शौर्यं तद्वत्ता इति स्ववृत्तिधर्मसजातीयधर्मवत्ता सम्बन्धेन बोधः भवति इति कृत्वा सिंहो माणवकः इति सामानाधिकरणेन यः प्रयोगः, अभेदबोधकः यः प्रयोगः, सः उपपाद्यते। भेदे सत्यपि अभेदबोधकः प्रयोगः उपपाद्यते। रूढं नाम लक्षयति विभजते च। विरामः अपेक्षते किञ्चित् 5 निमिषं। श्रीगुरुभ्यो नमः।